अनन्तरं पठामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। सती सप्तमी इति प्रयोगविषये नमस्कारः महोदय, स्वागतम्। सती सप्तमी इति प्रयोगविषये पाठः प्रचलति। कालं सूचयति, नाम यदा सूर्योदयः भवति तदा तत्क्षणे अन्धकारः नश्यति इति वाक्यं यदा भवति तादृश प्रयोगस्य ज्ञापनार्थं सति सप्तमी प्रयोगः भवति। नाम अन्धकारनाशः इति कार्यं सूर्योदयः ज्ञापयति। तत्र ज्ञापकक्रिया भवति सूर्योदयः। कं विषयं ज्ञापयति? अन्धकारस्य नाशं ज्ञापयति। तर्हि तादृशप्रयोगे सति सप्तमी भवति। यथा सूर्यः उदितः, यदा सूर्यः उदितः तदा अन्धकारः नष्टः अथवा नश्यति इति वाक्ये ज्ञापकक्रिया अस्ति सूर्योदयः, ज्ञाप्यक्रिया अस्ति अन्धकारस्य नाशः। तर्हि ज्ञापकक्रियायाः सप्तमी भवति उदिते। उदिते इति सप्तमी, तस्य तद् विशेषणमस्ति वस्तुतः, क्रिया विशेषणं भवति। विशेष्यम् अस्ति, विशेष्यः अस्ति सूर्यः। उदिते इति सप्तमी, तस्य विशेष्येपि सप्तमी, द्वयोः अपि सप्तमी भवति। प्रथमं विशेष्य अनन्तरं विशेष्यं। तर्हि सूर्ये उदिते अन्धकारः विनष्टः, अन्धकारः नश्यति इति वाक्यप्रयोगः भवति। तर्हि ज्ञापकक्रिया का अस्ति, ज्ञाप्यक्रिया का अस्ति इति अस्माभिः प्रथमम् अन्वेष्टव्यम्। इदानीं पुटसङ्ख्या अस्ति 104, 4,100 इति पुटसङ्ख्या। तत्र अभ्याससङ्ख्या अस्ति 9.3, नवमपाठस्य तृतीयः अध्यायः। यथोदाहरणम् एतेषु वाक्येषु ज्ञापकक्रिया का इति, तस्याः आश्रयभूतः कर्ता कः इति च लिखामः। एवमेव ज्ञाप्यक्रिया का इत्यपि मौखिकरूपेण वयं चिन्तनं कुर्मः। अध्यापके उपविष्टे छात्राः उपविष्टवन्तः। छात्राणाम् उपवेशनं ज्ञाप्यं भवति, ज्ञाप्यक्रिया। तर्हि तस् बोधयति किम्? अध्यापकस्य उपवेशनम्। तर्हि उपविष्टे तस्य विशेषस्यापि सप्तमी, अध्यापके छात्राः अपि उपविष्टवन्तः इति। तर्हि ज्ञापकक्रिया का अस्ति? अध्यापकस्य उपवेशनम्। तस्य आश्रयः कः? अध्यापकः। तर्हि द्वयोः सप्तमी, अध्यापके उपविष्टे छात्राः उपविष्टवन्तः। इदानीं द्वितीयं वाक्यं पश्यामः। पुष्पेषु विकसितेषु भ्रमराः आगताः। एतस्मिन् वाक्ये ज्ञापकक्रिया का अस्ति, तस्य आश्रयः कः? पुष्पाणि विकसितेषु ज्ञापकक्रिया पुष्पाणां विकसनं। विकासः अथवा विकसनं द्वयोरपि समानं। पुष्पाणां विकसनं ज्ञापकक्रिया, तस्याः आश्रयः अस्ति पुष्पाणि। द्वयोः अपि सप्तमी। पुष्पाणि इति बहुवचने इति कृत्वा पुष्पेषु इति बहुवचने भवति। अग्रिमं द्वितीयं वाक्यं। भोजने समाप्ते पिता कार्यालयं गतवान्। भोजने समाप्ते पिता कार्यालयं गतवान् इति वाक्यम्। अत्र अहं क्रमशः एकैकं पृच्छामि।
सः वदतु कृष्णमहोदय वाक्यं वदतु ज्ञापकक्रिया का अस्ति अत्र आश्रयः भोजनस्य समापनं ज्ञापकक्रिया हम्म, भोजनं ज्ञापकक्रिया सम्यक् अत्र कर्मपदम् आश्रयः अस्ति समाप्तम् इति कर्मणि भवति तप्रत्ययः भोजनं समाप्तं कस्य रामस्य कृष्णस्य कस्य कर्ता सः भोजनमत्र कर्मपदं पिताय भोजनं समाप्तम् पितुः भोजनं भोजन पितुः समाप्तं मित्रस्य मम कस्य अस्तु भोजने समाप्ते पिता कार्यालयं गतवान् तृतीयवाक्यं द्रव्ये नष्टे धनिकः दुःखी भवति एतस्य वाक्यस्य वरलक्ष्मी महोदये वदतु द्रव्यस्य नाशनं ज्ञापकक्रिया द्रव्यं क्रियायाः आश्रयः समीचीनं सुन्दरं वाक्यम् अग्रे पितरि कार्यालयं गते माता भोजनं कृतवती एकक्षरं कृपया अनेच ప్రిన్సిపల్ గారు వాళ్ళు వస్తారు ఆఫీస్ ఉంటుంది టీచర్స్ ఉంటారు కానీ ఆ టైంలో వెళ్ళచ్చు కదా ఆఫీస్ ఉంటుంది ప్రిన్సిపల్ గారిని కలవడం ఒకసారి జస్ట్ ఆయన చూడాలనుకున్నారు అంతే ఇంకా ఇంకా పేరు అడుగుతారో సరిపోతుంది అది ఇబ్బంది లేదు మీరు చెప్పి మాట్లాడచ్చు నేను ఒకసారి మాట్లాడతాను లేదంటే రేపు ఎల్లుండి ఒకసారి వీడియో కాల్ చేస్తాను నేను వాట్సాప్ కాల్లో కలిపి ఆన్లైన్లో వాళ్ళని కలుపుతాను సరిపోతుంది అది చెప్తాను సెలవుల తర్వాత వస్తారని చెప్పేస్తాను మాట్లాడతాను ముందర రేపు నేను ఆయనతో మాట్లాడతాను మాట్లాడి ఇట్లా వాళ్ళు ఊర్లో ఉన్నారండి అది తర్వాత వస్తారు ఒకసారి వాళ్ళు కలపడమంటే ఆన్లైన్లో కలుపుతానని చెప్తాను నేను దాన్ని బట్టి నేను చెప్తాను సరే సరే అలాగే నేను రేపు ఉదయం పూట పగలపూట ఆయనకు ఫోన్ చేసి ఇట్లాగా ఇదండి 10 రోజులు పడుతుంది మీరు ఆన్లైన్ కలపండి ఇప్పుడే కలుపుతానని చెప్పి మాట్లాడిస్తాను సరే అప్పుడు ఆయన చెప్పిన దాన్ని బట్టి మనం చేద్దాం ఓకే क्षम्यतां एका अनिवार्य दूरवाणी आगता अस्ति भवतु वचनं श्रूयते खलु मम आम् नमस्कारः महोदय पेज् नम्बर् महोदय 104 अस्तु 104 चलति इदानीम् अग्रिमं वाक्यं द्रव्ये नष्टे धनिकः दुःखी भवति दुःखं जातम् इति ज्ञाप्यक्रिया दुःखस्य अनुभवः द्रव्यनाशः ज्ञापकक्रिया द्रव्यमस्ति ज्ञापकक्रियायाः आश्रयः तावत्पर्यन्तं वयं पठितवन्तः अग्रिमम् अच्छा पितरि कार्यालयं गते माता भोजनं कृतवती इति वाक्यम् आरब्धवन्तः तद्वाक्यं रमणम्म महोदय वदति वा आं महोदय पितरः कार्यालयं गमनं पितुः ज्ञापकक्रिया कार्यालयगमनं पितुः कार्यालयं गमनं ज्ञापकक्रिया पिता क्रियायाः आश्रयः सम्यक् उत्तमम् अग्रे अग्रजायां गृहम् आगतायां सर्वे सन्तुष्टाः एतस्मिन् वाक्ये ज्ञापकक्रिया का अस्ति क्रियायाः आश्रयः कः अस्ति एतद् वाक्यं हेमा भगिनी वदतु हेमकुमारी महोदय नमस्कारः महोदय अग्रजायाः आगमनं ज्ञापकक्रिया क्रियायाः आश्रयः अग्रजा समीचीनम् उत्तमम् एवम् इदानीं सामान्यवाक्यद्वयस्य नाम ज्ञापकक्रिया एकस्मिन् वाक्ये ज्ञाप्यक्रिया द्वितीयवाक्ये अस्ति तत्र सति सप्तमी प्रयोगस्य अभ्यासः चलति शिक्षकः आगतः छात्रः तूष्णीम् अभवन् शिक्षकः आगतः
तद्दृष्ट्वा छात्राः तूष्णीम् उपविष्टवन्तः। नाम छात्रस्य तूष्णीभावस्य कारणमस्ति, ज्ञापकमस्ति शिक्षकस्य आगमनं। तस्य आश्रयः अस्ति शिक्षकः, अतः तत्र सप्तमी शिक्षके आगते छात्राः तूष्णीम् अभवन्। अत्र सति इति प्रयोगः पुंलिङ्गे अस्ति। कदाचित् यदि स्त्रीलिङ्गे चेत् बहुवचने चेत् तदनुसारं प्रयोगः करणीयः। सति सतोः सत्सु पुंलिङ्गे, सति सत्यो सतोः सत्सु। स्त्रीलिङ्ग नपुंसकलिङ्गे अपि समानम्। स्त्रीलिङ्गे सत्यां सत्योः सतीषु, नद्यां नद्योः नदीषु इव रूपं भवति। पुंलिङ्गे चेत् सति सतोः सत्सु इति रूपाणि। तत् स्मृत्वा वयं वाक्याभ्यासं कुर्मः। प्रातःकालः जातः, माता उत्थितवती इति वाक्यम्। एतस्य अन्नपूर्णा भगिनी सति सप्तमी प्रयोगं वदतु। महोदय, प्रातःकालः जातः, माता उत्थितवती। अत्र सति सप्तमी पदं प्रयोगः कथं भवति? इदानीमेव अस्तु, इदानीमेव आगतवती। श्रीराममूर्ति महोदय, भवान् वदतु। श्रीराममूर्ति महोदय, नमस्कारः। वदतु। प्रातःकाले माता उत्थितवती। पुनः वदतु, भवतः वाय्स् कट् अभवत्। प्रातःकाले जाते सति माता उत्थितवती। समीचीनं। कालः पुंलिङ्गे, अतः सति पुंलिङ्गे, समस्या नास्ति। प्रातःकाले जाते सति माता उत्थितवती। अत्र सति इति प्रयोगः अनिवार्यः नास्ति। అది మనకి సతి సప్తమి ఉంది అని తెలియడం కోసము సతి సత్యాం సతీషు అనేది ప్రయోగం చేస్తామే తప్ప అది లేకపోయినా కూడా వాక్యం అవుతుంది. ప్రాతःకాలే జాతే మాతా ఉత్థితవతి అనేది కూడా వాక్య ప్రయోగం శుద్ధం. ఇదాनीं భోజనం సమాప్తం. महोदय, अन्नपूर्णा महोदय, अहं भोजनं समाप्तं। पिता कार्यालयं गतवान्। भोजने समाप्ते सति पिता कार्यालयं गतवान्। लेखते भोजनं समाप्तं, भोजने समाप्ते पिता कार्यालयं गतवान्। उत्तमम्, उत्तमं, समीचीनम्। अग्रे तृतीयं वाक्यम्। इदानीं बहुवचने अस्ति, अतः जागरूकतया वदामः। स्नेहिताः गताः, अहं भोजनं कृतवान्। भानुमहोदय वक्तुं शक्नोति? महोदय, पुंलिङ्गं महोदय, स्नेहितेषु आगते, स्नेहितेषु गतेषु सत्सु अहं भोजनं कृतवान्। समीचीनं। स्नेहितेषु गतेषु अहं भोजनं कृतवान्। उत्तमं वाक्यम्। अग्रे चतुर्थं वाक्यं। सख्यौ आगते, आगते इति स्त्रीलिङ्गे, पुंलिङ्गे चेत् आगतौ इति भवति। आगते इति स्त्रीलिङ्गद्विवचनं, द्विवचने सख्यौ आगते अनुजा क्रीडितुं गतवती। वैष्णवी महोदय वदति वा? आम् महोदय, सख्योः द्विवचनं खलु। सख्योः आगतयोः सख्योः अनुजा क्रीडितुं गतवती। सुन्दरं, समीचीनं, धन्यवादः। अग्रे माता परीक्षा सन्निहिता, छात्राः पठने निरताः। कस्तूरी महोदय वदति वा? आं महोदय, परीक्षायां सन्निहितायां सत्यां छात्राः पठने निरताः अभवन्। समीचीनं। परीक्षा स्त्रीलिङ्गे, अतः परीक्षायां सन्निहितायाम् इति भवति। गायत्री देवी महोदय अग्रिमं वाक्यं। माता अस्वस्था जाता, पिता पाकम् अकरोत्। माता अस्वस्था, मातरि अस्वस्थायां जातायां सत्यां पिता पाकम्
अगर मातरि अस्वस्थायां जातायां सत्यां पिता पाकम् अकरोत्। समीचीनं, वाक्यं सुन्दरम्। अत्र अस्वस्था इत्यपि शब्दः अपि विशेषणमेव, स्वस्थ अतः तत्रापि सप्तमी भवति। माता अस्वस्था जाता, त्रीणि अपि स्त्रीलिङ्गे सन्ति, त्रिषु अपि सप्तमी भवति। किमर्थं? मातृशब्दस्यैव विशेषणम् अस्वस्था, मातृशब्दस्यैव विशेषणं जाता, अतः त्रिषु अपि सप्तमी। मातरि अस्वस्थायां जातायां पिता पाकम् अकरोत् इति वाक्यं भवति। మహోదయ డౌట్ గా ఉంది మహోదయ, సందేహం. మాత అన్నప్పుడు మరి బహువచనంలో పెట్టాలి కదా, మరి మాత మాతరో మాతారహ అలా అనాలా, అయితే సప్తమి విభక్తిలో మాతరి మాతరో మాతృషు అని పెట్టాలా? అప్పుడు అమ్మ ఎంతమంది ఉన్నారు అక్కడ వాక్యంలో? ఒక్కళ్ళే, అంటే బహువచనం. కరెక్టే మహోదయ, కరెక్టే, క్షమ్యతాం. वाक्ये किम् एकवचनं, जाताः इति चेत् बहुवचनं। అవును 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 మహోదయ. अग्रे अग्रिम कृष्णमहोदय अग्रिमं वाक्यं वदतु। अवसरः प्राप्तः, सखी मह्यं दूरभाषां कृतवती। अवसरे प्राप्ते सति सखी मह्यं दूरभाषां कृतवती। समीचीनं। श्रीफणि महोदये अग्रिमं वाक्यम्। आं महोदय। द्रव्यं नष्टं धनिकः दुःखी अभवत्। द्रव्ये नष्टे सति धनिकः दुःखी अभवत्। उत्तमम्। अग्रे अत्र कौण्डिन्य महोदय अग्रिमं वाक्यम्। वृक्षः पतितः वाहनानि स्थगितानि। वृक्षे वृक्षे सप्तमी करोतु साक्षात्। वृक्षे पतिते वाहनानि स्थगितानि। समीचीनम्। अत्र वाहनानि स्थगितानि इति बहुवचनं दृष्ट्वा वृक्षपतने सन्देहं न करोतु, एकः एव वृक्षः, वाहनानि बहूनि। అత్ర సంశయం अस्ति। వృక్షే పతితే, ఒక చెట్టు పడింది కానీ దానివల్ల ఆగిపోయిన వాహనాలు ఎక్కువ వచ్చు। పతితే వృక్షే పతితే వాహనాన్ని స్థగితాनि। अत्र यम् इति कस्यापि नाम अस्ति महोदय। लक्ष्मीशेष महोदय। लक्ष्मी महोदय वदतु। श्रीरामः वनं गतः, दशरथः प्राणान् त्यक्तवान्। श्रीरामे वनं गते सति दशरथः प्राणान् त्यक्तवान्। वनम् इत्यत्र सप्तमी किमर्थं नास्ति? द्वितीया विभक्ति महोदय। आं महोदय। अतः कर्तृपदस्य अत्र गतः कर्ता तत्रैव सप्तमी, कर्मपदे सप्तमी नास्ति। सम्यक्, सर्वेपि वाक्यानि सम्यक् उक्तवन्तः। एतादृशवाक्यानि भवन्तः स्वयं विचिन्त्य लेखितुं शक्नुवन्ति। यदा तदा इति वाक्यानि वयं सम्भाषणशिबिरे वा कुत्रापि अभ्यासं कृतवन्तः, तत् स्वीकृत्य वयं बहूनि वाक्यानि लेखितुं शक्नुमः। इदानीं ज्ञापकक्रियायाः आश्रयः कर्म अस्ति, तादृशानि उदाहरणानि पश्यतु। यथा उदाहरणं पूर्वतनवाक्ये वयं भोजनं समाप्तम् इत्यत्र चिन्तितवन्तः। एतावत्पर्यन्तं कर्तृपदस्य अभ्यासः कृतः, कर्मपदस्यापि भवति सप्तमी। कथं? शिक्षकः श्लोकं पाठितवान्, तदा छात्राः अर्थं लिखितवन्तः इति सामान्यं वाक्यम्। एतदेव अहं कर्मणि करोमि। शिक्षकेन श्लोकः पाठितः, छात्राः तस्य अर्थं लिखितवन्तः। शिक्षकेन श्लोकः पाठितः सामान्यवाक्यं, छात्राः अर्थं लिखितवन्तः द्वितीयं सामान्यं वाक्यम्। इदानीम् अर्धलेखनं ज्ञाप्यक्रिया। ज्ञापकक्रिया अस्ति श्लोकस्य पाठनमस्ति, पाठितः अस्ति कः? श्लोकः। तर्हि ज्ञापकक्रियायाः सप्तमी, तदाश्रयः अस्ति श्लोकः कर्मणि, अतः तत्र सप्तमी भवति। श्लोके पाठिते అంటే జ్ఞాపక క్రియకు సప్తమి వస్తుంది, దాన్ని ఆశ్రయించినటువంటి విశేష్యానికి కూడా సప్తమి,
ఇక్కడ పాఠితే అన్న వాక్యంలో విశేష్యము శ్లోకము, పాఠన క్రియ, అది విశేషణం. విశేషణానికి సప్తమి, విశేషానికి కూడా సప్తమి. కర్తకే రావాలనే నియమం లేదు, ఎందుకంటే క్రియ ద్వారా ఈ వాక్యంలో కర్మ చెప్పబడుతుంది. పాఠితః కః శ్లోకः, अतः तत्र सप्तमी, कर्तृपदस्य अत्र सप्तमी न भवति, कर्मणि प्रयोगे तृतीयायाः एव प्रयोगः. तर्हि शिक्षकेन श्लोके पाठिते छात्राः अर्थं लिखितवन्तः इति वाक्यं. यदा शिक्षकेन श्लोकः पाठितः तदा छात्राः तस्य अर्थं लिखितवन्तः इत्यर्थः. अत्र द्वे क्रिये स्तः. के ते? पाठनक्रिया, लेखनक्रिया. शिक्षकस्य पाठनं ज्ञापकक्रिया, छात्राणां लेखनं ज्ञाप्यक्रिया. एवं छात्रकालविषये तयोः क्रिययोः ज्ञाप्यज्ञापकभावः सम्बन्धः अस्ति. नाम पूर्वं पाठनं समाप्तम्, अनन्तरम् अर्थलेखनं, पूर्वापरम् अस्ति कालविषये. तत्र ज्ञापकक्रियायाः आश्रयः पाठनमित्यत्र शिक्षकः नास्ति, श्लोकः अस्ति. कारणं पाठितः इति कर्मणि प्रयोगः, कर्मपदम् उक्तमस्ति, श्लोकशब्दः उक्तः अस्ति. अतः ज्ञापकक्रियायाः पाठितः इत्यत्र ज्ञापकक्रियायाः आश्रयः अस्ति श्लोकः. अतः श्लोकशब्दात् सप्तमी, तस्य विशेषणस्य पाठिते इत्यत्रापि सप्तमी इति द्वयोः अपि सप्तमी विभक्तिः भवति, विशेषणविशेष्यभावनियमानुसारम्. इदानीं कर्मपदस्यैव वयम् अभ्यासं विशेषरूपेण कुर्मः. अध्यापकेन प्रश्नः कृतः, छात्रा उत्तरं दत्तवती, उक्तवती इति सामान्यवाक्यद्वयम्. अत्र ज्ञापकक्रिया अस्ति प्रश्नकरणं, तस्य आश्रयः अस्ति प्रश्नः. तथा अध्यापकेन प्रश्ने कृते छात्रा उत्तरम् उक्तवती इति अभ्यासः. पुनः एकैकं वाक्यं स्वीकृत्य वयम् अभ्यासं कुर्मः. प्रथमं वाक्यं वदति सरस्वती महोदये. प्रथमवाक्यं ज्ञापकक्रिया का अस्ति, क्रियायाः आश्रयः कः अस्ति? सरस्वती महोदये अस्ति? प्रायः मैक् समस्या अस्ति. वरलक्ष्मी महोदय भवती वदतु. आं महोदय. भिक्षुकेन अन्ने प्राप्ते भोजनं कृतम्. अन्ने प्राप्ते अन्नस्य प्रापणम् इति ज्ञापकक्रिया महोदय. सत्यम्. अन्नं क्रिया आश्रयः. अन्नस्य प्राप्तिः इति वदतु सम्यक्. अन्नस्य प्राप्तिः ज्ञापकक्रिया, क्रियायाः आश्रयः अस्ति अन्न. सुन्दर. अग्रे अग्रिमवाक्यं श्रीफणि महोदय भवती वदतु. आं महोदय. मधुरे गीते श्रुते बालकाः सन्तुष्टाः. गीतस्य श्रवणं ज्ञापकक्रियाः, क्रिया आश्रयः गीतं. समीचीनं. गीतमस्ति. तर्हि मधुरे इति सप्तमी किमर्थमस्ति? मधुरे विशेषणमस्ति. गीतस्य विशेषणमस्ति, विशेषणमस्ति. कर्तृपदम्. यदा भिक्षुकेन अध्यापकेन तत्र तृतीया अस्ति, तानि पदानि कर्तृपदानि. मधुरमिति गीतस्य विशेषणमस्ति. सुन्दरं. कृष्णमहोदय अग्रिमं वाक्यं. मात्रा कथायां श्रावितायां पुत्री सुप्ता. कथायाः श्रावणं ज्ञापकक्रिया, कथा क्रियाश्रयः. समीचीनं. कथा क्रियाश्रयः, कथायाः श्रावणं ज्ञापकक्रियाश्रयः. गायत्री महोदय अग्रिमं वाक्यं वदतु. आं महोदय. मया पुस्तके पठिते विषयः ज्ञातः. पुस्तकस्य पठनं ज्ञापकक्रिया, पुस्तकं क्रियायाः आश्रयः. सुन्दरं. समीचीनम्. अन्नपूर्णा महोदय अग्रिमं वाक्यम्. आं महोदय. अग्रजया
फलेषु फलेषु खादितेषु माता सन्तुष्टा। अग्रजया फलेषु अग्रजया फलेषु खादितेषु माता सन्तुष्टा। फलस्य फलेषु बहुवचनं कावति। फलानां खादनं ज्ञापकक्रिया। सन्तुष्टः माता सन्तुष्टः अनदि क्रियाश्रयः। सन्तुष्टः कर्मपदं खलु अत्र। फलं क्रिया फलानां खादनं क्रिया ज्ञापकक्रिया, फलं कर्मपदं क्रियाश्रयः। आम् महोदय, सम्यक्। एवमेव वयं कौण्डिन्यमहोदय वदतु। महोदय अत्र द्वे क्रिया अस्ति। अहम् एकं क्रिया एव चर्चां। द्वितीयक्रिया का अस्ति? द्वितीयक्रिया भिक्षुकेण अन्नं प्राप्ते भोजनं कृतम्। अन्तिमक्रियाया अस्ति सा ज्ञाप्यक्रिया। ज्ञाप्यक्रियायां सति सप्तम्यां परिवर्तनं न भवति। किं जातं? माता सन्तुष्टा। कदा? फलानि सन्तुष्टा। तत्र ज्ञापकं किमस्ति? फलखादनं। क्रियाश्रयः कः? फलं। विषयः ज्ञातः अस्ति। कदा? पुस्तकस्य पठनेन। पुस्तकस्य पठनं ज्ञापकक्रिया, तस्य आश्रयः अस्ति पुस्तकम्। एवम्। अतः अग्रिमं ज्ञाप्यक्रिया మార్పు ఉండదు, వాక్య పరివర్తనం न भवति। పరివర్తనం అస్తు ఇది జరిగింది ఎప్పుడు అంటే ఈ సందర్భంలో, దీని తర్వాత దీని వలన ఇది జరిగింది, దీని సందర్భంలో ఇది జరిగింది అని చెప్పేటప్పుడు చోట జ్ఞాపక క్రియాయాం ఏవ సప్తమి। జ్ఞాప్య క్రియాయాస్తి భోజనం కృతం, సంతుష్టః, సుప్తా, జ్ఞాతः, సంతుష్ట, ఏతేషు పరివర్తనం न भवति। अस्तु। तद् पूर्वतनवाक्येषु वयं तदेव कृतवन्तः। प्रायः भवान् स्मरति चेत् प्रथमाभ्यासे 9.3 मध्येपि भवान् पश्यतु, पुष्पेषु विकसितेषु भ्रमराः आगताः। भ्रमराणाम् आगमनं ज्ञाप्यक्रिया अस्ति। भ्रमराः कदा आगताः? पुष्पाणां विकसनं ज्ञापकक्रिया, तस्य आश्रयः पुष्पाणि। एतावनेव अभ्यासः कृतः अस्ति अस्माभिः। 104 मध्ये अस्ति 9.3 अभ्यासः। इदानीं वयं सामान्यवाक्यद्वयं श्रुत्वा अथवा एकं वाक्यं श्रुत्वा यदा तदा इति वाक्यं सति सप्तम्यां परिवर्तयामः। यदा मार्जालः दृष्टः तदा शुनकेन भषितं। किं जातं? शुनकः भषितवान्, शुनकेन भषितं। सा क्रिया कदा प्रवृत्ता? यदा सः मार्जालं दृष्टवान्। तर्हि ज्ञापकक्रिया अस्ति मार्जालस्य दर्शनम्। अतः तत्र दृष्टे इति सप्तमी। कस्मिन् दृष्टे? मार्जाले दृष्टे शुनकेन भषितम्। अत्र कर्तृपदं शुनकः। शुनकः मार्जालं दृष्टवान्, अनन्तरं शुनकेन भषितम् इति कर्तृपदं शुनकः अस्ति। मार्जाले दृष्टे सति शुनकेन भषितम् इति वाक्यम्। इदानीम् अग्रे पश्यामः। एकैकं वाक्यं स्वीकृत्य। कस्तूरी महोदये, यदा भीष्मस्य शङ्खनादः श्रुतः तदा अर्जुनः चिन्ताकुलः जातः। यदा भीष्मस्य शङ्खनादे श्रुते। सप्तमी कुर्मः। यदा इति पदस्य आवश्यकता नास्ति। भीष्मस्य शङ्खनादे श्रुते तदा अर्जुनः, क्षम्यतां, भीष्मस्य शङ्खनादे श्रुते अर्जुनः चिन्ताकुलः जातः। धन्यवादः। उत्तमं। वैष्णवी महोदय, अग्रिमं वाक्यम्। यदा अवसरः प्राप्तः तदा सा दूरभाषां कृतवती। अवसरे प्राप्ते सति सा दूरभाषां कृतवती। रमणम्मा महोदये। धन्यवादः महोदय। यदा सखीभिः पद्यं गीतं तदा सा नृत्तवती। सखीभिः
पद्ये गीते सति सा नृत्तवती। उत्तमम् उत्तमं समीचीनं। हेमकुमारी महोदये। यदा जनैः चोराः गृहीताः तदा आरक्षकाः आगताः। जनैः चोरेषु गृहीतेषु सतीषु कदण्डि सत्सु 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 आरक्षकाः आगताः। उत्तमं वाक्यं। भानुमहोदये। महोदय यदा मात्रा पितृवचनं स्मारितं तदा अग्रजः आपणं गतवान्। मात्रा पितृवचने स्मारिते सति अग्रजः आपणं गतवान्। उत्तमं। सर्वेपि सम्यक् वाक्यानि उक्तवन्तः। एतेषु अभ्यासेषु ज्ञापकक्रियायाः क्तप्रत्ययान्तेन शब्देन प्रतिपादनं वर्तते। अधस्तनवाक्येषु ज्ञापकक्रियायाः क्तवतु प्रत्ययान्तेन शब्देन प्रतिपादनं भवति। कथं? गोपालः गतवान्, अनुजा तस्य प्रकोष्ठं प्रविष्टवती। यदा गोपालः बहिर्गतवान् तदा अनुजा गोपालस्य प्रकोष्ठं गतवती, प्रविष्टवती। अनुजायाः गृहप्रकोष्ठप्रवेशस्य ज्ञापकक्रिया अस्ति गोपालस्य गमनम्। नाम अनुजा कदा प्रकोष्ठं गतवती? यदा गोपालः बहिर्गतवान्। यावत्पर्यन्तं गोपालः आसीत् तावत्पर्यन्तं सः न गतवती इति भावः। तर्हि गतवान् इत्यपि क्रियाविशेषणमेव अस्ति, नाम कर्तृपदस्य क्रियारूपविशेषणमस्ति। तर्हि यथा गतः गते, दृष्टः दृष्टे इति अस्ति, तथा गतवती इत्यत्रापि सप्तमी भवति। गोपाले गतवती, अनुजा तस्य प्रकोष्ठं प्रविष्टवती इति वाक्यं। तस्य प्रयोगः कथं भवति इत्युक्ते पुंलिङ्गे नपुंसकलिङ्गे च समानं। गतवती गतवतोः गतवत्सु, दृष्टवती दृष्टवतोः दृष्टवत्सु, लिखितवती लिखितवतोः लिखितवत्सु, पाठितवती पाठितवान् इत्यस्य पाठितवती पाठितवतोः पाठितवत्सु, आगतवती आगतवतोः आगतवत्सु। आगतवती इति ह्रस्वः सप्तमी एकवचनं पुंलिङ्गे। गतवती चेत् बालिका, नदी इति ईकारान्तस्त्रीलिङ्गशब्दः। द्वयोः मध्ये भेदः अस्ति, जानन्तु। गतवती गतवतोः गतवत्सु इति पुंलिङ्गे, नपुंसकलिङ्गे च। स्त्रीलिङ्गे नद्यां नद्योः नदीषु, गतवत्यां गतवत्योः गतवतीषु इति प्रयोगः। तर्हि अत्रापि भवति, किन्तु गतवान् इति कर्तरि अर्थे भवति। अतः एतानि वाक्यानि कर्तरि एव भवन्ति, कर्मणि न भवन्ति। कारणं क्तप्रत्ययः कर्तरि अपि भवति, कर्मणि अपि भवति। किन्तु गतवान् गतवती इति पदद्वयं कर्तरि एव। अत्र कर्तृपदस्य सप्तमी, गतवती इति क्रियापदस्य ज्ञापकक्रियायाः अपि सप्तमी इति स्मर्तव्यं। कर्मपदस्य सप्तमी अत्र न भवति। कर्मपदस्य बोधः क्रियाद्वारा अत्र न भवति। यथा उदाहरणं क्तवतु प्रत्ययान्तं प्रयुज्य सति सप्तमी वाक्यानि लिखता। यदा पिता गतवान् तदा शिशुः रुदितवान्। पितरि गतवती शिशुः रुदितवान्। शिशोः रोदनं कदा प्रवृत्तं? पिता यदा गतवान्। अतः गतवती पितरि शिशुः रुदितवान् इति पितृपदशब्दस्य कर्तृपदस्यापि सप्तमी, गतवान् इति क्रियापदस्यापि सप्तमी भवति। तर्हि अग्रिमं वाक्यं वयं वदामः। कुमारी महोदये, प्रथमं वाक्यं वदतु। आं महोदय। यदा नृपः सूचितवान् तदा सैनिकाः धावितवन्तः। नृपे सूचितवती, सैनिकाः धावितवन्तः। अत्र पीवीआर इति कोऽपि अस्ति? पीवीआर। आम् महोदय। भवत्याः वाक्यं सुन्दरमस्ति। अग्रे पीवीआर इति कोऽपि अस्ति। नाम किं भवत्याः भगिनी? पीवीआर शिरीषा महोदय। शिरीषा महोदय, वदतु वदतु। वाक्यं वक्तुं शक्नोति?
यदा गुरुः आहूतवान् तदा शिष्याः आगतवन्तः गुरौ आहूतवती शिष्याः आगतवन्तः गुरौ आगतवती आहूतवती शिष्याः आगतवन्तः सुन्दर अग्रिमवाक्यं तत्र सरस्वती महोदया अस्ति वा आम् आम् महोदय चतुर्थं वाक्यं यदा नेता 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 इत्युक्ते नायकः इति ऋकारान्तशब्दः पिता इव शब्दः नेता नेतारौ नेतारः पिता पितरौ पितरः पिता पिता नेतरी अनल नेतरी आगतवती नेतरी आगतवती जनाः करताडनं कृतवन्तः सुन्दर समीचीनम् अग्रे अत्र राम इति कोऽपि कापि अस्ति रामः वा रमा वा RAMA इति महोदय रमादेवी महोदय यदा वृक्षः पतितवान् तदा वाहनानि स्थगितानि वृक्षे वृक्षायां पतितवती वाहनानि स्थगितानि स्थगितवती చెప్పాలి కదా మహోదయ అగ్రిమవాక్యం పరివర్తితం न भवति వాహనాన్ని స్థగితాని యాజ్ ఇట్ ఇస్ తర్వాత వాహనాన్ని స్థగితాని వృక్షే సప్తమి పతితవతి సప్తమి వృక్షే పతితవతి వాహనాన్ని స్థగితాని అంటే ఇప్పుడు వృక్షాయాం చెప్పకూడదు కదా మహోదయ మనము స్త్రీలింగ శబ్దः నాస్తి ఖలు వృక్షే పతితవతి వాహనాన్ని స్థగితాని ఇక్కడ పతితవతి అనేది స్త్రీలింగ శబ్దం కాదు పతితవాన్ అనే దాని యొక్క సప్తమి వచనం అస్తు మహోదయ నేను అది స్త్రీలింగమే అనుకున్నాను समीचीनम् अग्रे इदानीं प्रसादराव महोदय नमस्कारः महोदय यदा माता आगतवती तदा वयं भोजनं कृतवन्तः मातरि आगतवत्यां वयं भोजनं कृतवन्तः समीचीनं सुन्दरं మహోదయ ఆగతవత్యాం ఎలా చెప్పరా మహోదయ ఆగతవతి అనేటువంటి స్త్రీలింగ శబ్దం का आगतवती माता मातरिति सप्तमी तर्हि आगतवती इत्यत्रापि सप्तमी नदी इत्यस्य नद्याम् आगतवती आगतवत्यां स्त्रीलिंगं కాబట్టి ఇందాక పతితవాన్ అనేది పుంలింగం కాబట్టి పతితవతి పుంలింగం आगतवती नदी शब्दवत् नद्यां नद्योः नदीषु आगतवत्यां आगतवत्योः आगतवतीषु एवं रूपाणि उत्तमम् अग्रे कुमारी महोदय भवती वदतु आं महोदय यदा बालिकौ क्रीडितवन्तौ तदा माता बालकौ क्रीडितवन्तौ तदा माता वार्तापत्रिकां पठितवती बालकयोः क्रीडितवतोः माताः वार्तापत्रिकां पठितवती अत्र माता विसर्गः नास्ति महोदय माताः అని విసర్గ పొరపాటున ఉచ్చరించారు అది లేదని చెప్తాను ఓకే మహోదయ अग्रे हेमकुमारी महोदये यदा शिक्षिका पाठितवती तदा छात्रः विषयम् आगतवान् वस्तुतः अवगतवान् अवगतवान् शिक्षिकायां पाठितवत्यां छात्राः विषयम् अवगतवान् सम्यक् शिक्षिकायां पाठितवत्यां छात्रः विषयम् अवगतवान् समीचीनं वैष्णवी महोदय अग्रिमं वाक्यं यदा धनिकः विज्ञापिकं दृष्टवान् तदा सुहृत् आगतवान् धनिके विज्ञापिकां दृष्टवती
सुहृत् आगतवान् दृष्टवती दीर्घः अस्ति दृष्टवती ह्रस्वः ओके किन्तु धनिकः उच्चारणं दीर्घः इव अभवत् दीर्घः नास्ति धनिके महोदय विद्यापिकां दृष्टवती सुहृत् आगतवान् वदतु अत्र सती इति सत्यं न वा महोदय स्थापनं సతీ సత్యం అనేటువంటిది ఏ వాక్యంలో అయినా అనివార్యము కాదు అది లేకపోయినా కూడా వాక్యం అర్థం अस्तु महोदय धन्यवादः సతి అనేది ఒక విశేషణం లాంటిది धन्यवादः అగ్రే గాయత్రి మహోదయ महोदय यदा गायिका पद्यं गीतवती तदा बालकौ वाद्यं वादितवन्तौ गायिकायां पद्यं गीतवत्यां बालकौ वाद्यं वाहितवन्तौ सुन्दर समीचीनं कृष्ण महोदय आं महोदय यदा मित्राणि आगतवन्ति तदा वयं चलनचित्रं दृष्टवन्तः मित्रेषु आगतवत्सु सत्सु वयं चलनचित्रं दृष्टवन्तः समीचीनम् उत्तमम् इदानीम् अग्रिमम् अधस्तनवाक्येषु वस्तुतः किञ्चित् अस्माभिः अवगन्तव्यः विषयः अस्ति कर्तृपदस्य वा कर्मपदस्य वा क्रियां बोधयितुं त्रिविधविशेषणानि भवन्ति त्रिविधविशेषणानि एकं तु भूतकालस्य विशेषणद्वयम् एकं क्तवतु द्वितीयं क्ता क्तप्रत्ययः गतः लिखितः दृष्टः इति भवति कर्तरि अपि भवति कर्मणि अपि भवति तद् क्रियाविशेषणं बोधयति नाम यः बालकः अस्ति सः पूर्वमेव गतवान् आगच्छति इति सामान्यवाक्यं गतः इति छात्रस्य विशेषणं द्वितीयं विशेषणमस्ति केवलं कर्तरि भूतकाले गतवान् गतवती इति पदं तदपि विशेषणं भवति कर्तृपदस्य तृतीयं विशेषणम् एवमेव क्रियां बोधयति शत्रु प्रेजेंट कंटिन्यूस टेन्स इति वयं वदामः तत्रापि पश्यन् गच्छन् पठन् लिखन् इति कर्तृपदस्य विशेषणं भवति अपरमेकमस्ति शानच् प्रत्ययः तदपि कर्तृपदस्य एव विशेषणं तर्हि यदि तत् पदं ज्ञापकं भवति अन्यस्याः क्रियायाः ज्ञापिका भवति तर्हि पश्यन् इत्यत्रापि सप्तमी भवति यदा उदाहरणं पश्यन्तु प्रदीपः चलनचित्रं पश्यन् आसीत् तत्क्षणे विद्युत् गता यस्मिन् समये सः पश्यन् आसीत् तत्समये विद्युत् गता इति क्रियां बोधयति ज्ञापयति प्रदीपस्य चलनचित्रदर्शनम् ఏ సమయంలో విద్యుత్ పోయింది అంటే అతను చూస్తూ ఉన్న సమయంలో ఇది భావः तर्हि तस्यापि सप्तमी भवति यदा प्रदीपे चलनचित्रं पश्यति विद्युत् गता वृक्षः कम्पमानः अस्ति वानराः तत्र क्रीडन्ति यदा वायुः वाति वृक्षाः कम्पन्ते तर्हि तत्रापि सति सप्तमी भवति वृक्षे कम्पमाने वानराः आनन्देन कूर्दनं कृत्वा क्रीडन्ति वृक्षे कम्पमाने सति वानराः तत्र क्रीडन्ति इदानीं शत्रुप्रत्ययः केषां धातूनां भवति प्रायः स्मरन्ति इति अहं केवलं प्रश्नं शांस् प्रत्ययः तर्हि उभयपदी धातूनां किं भवति द्वयमपि भवति महोदय द्वयमपि यदि तद् भवन्तः परस्मैपदीरूपं चिन्तयन्ति गच्छति पठति लिखति यदा पचति पचते रूपद्वयं तर्हि पचन् इत्यपि भवति पचमानः इत्यपि भवति करोति कुरुते करोति कुरुतः कुर्वन्ति इति परस्मैपदं कुरुते कुर्वाते कुर्वते इति आत्मनेपदं तत्र रूपद्वयं यथा कुर्वन् कुर्वन्तौ कुर्वन्तः
कुर्वन्तं कुर्वन्तौ कुर्वतः इति शत्रु कुर्वाणः इति रूपं भवति। किन्तु तत् महोदय उभयपदी धातूनाम् उपरि एव खलु महोदय एतत् अन्यत् नास्ति खलु। सत्यं तदेव वदामि खलु परस्मैपदी धातूनां शत्रु आत्मनेपदी धातूनां शानच् उभयपदी धातूनां शत्रु अपि भवति शानच् अपि भवति। प्रश्नः सः एव मम। अस्तु महोदय अवगतम्। उभयपदी धातूनां शत्रु वा शानच् वा इति प्रश्नः तस्य उत्तरं शत्रु अपि अस्ति शानच् अपि अस्ति। तर्हि धातुः कः तदनुसारं शत्रुप्रत्ययः चेत् तदनुसारं रूपाणि कथं भवन्ति। गच्छति इति शब्दः तस्य गच्छति गच्छतोः गच्छत्सु पठन् पठति पठतोः पठत्सु लिखति लिखन् लिखति लिखतोः लिखत्सु वदन् रूपाणि कथं भवन्ति। वदति वदति वदतोः वदत्सु नयति नयति नयत्सु। इदानीं स्त्रीलिङ्गे चिन्तयामः। पठन् पठन्ति तस्य रूपाणि पठन्त्यां पठन्त्योः पठन्तीषु गच्छन्ति गच्छन्त्यां गच्छन्त्योः गच्छन्तीषु लिखन्ति लिखन्तीषु वदन्त्यां वदन्त्योः वदन्तीषु नयन्ति नयन्त्योः नयन्तीषु एवं रूपाणि भवन्ति। तदनुसारं सति सप्तमी अभ्यासः इदानीम् अग्रे भविष्यति। नियमः समानः। ज्ञापकक्रिया ज्ञाप्यक्रिया द्वयं भवति। ज्ञापकक्रियायां किमपि परिवर्तनं न भवति। ज्ञापकक्रियायां तदाश्रयस्यापि सप्तमी भवति। यथा यदा गोपालः गच्छन् आसीत् तदा आपोजिट् डैरेक्षन् मध्ये अनुजा प्रकोष्ठं गतवती। गोपाले गच्छति शत्रुप्रत्ययस्य सप्तमी अनुजा तस्य प्रकोष्ठं गतवती। पूर्ववाक्यं गोपाले गतवती भूतकालक्रियापदम्। इदानीं प्रेजेंट कंटिन्यूस् వెళుతూ ఉన్నప్పుడు అతను వెళుతూ ఉండగా ఆమె గదిలోకి వచ్చింది ఇది అర్థం। గోపాలే గచ్చతి అనుజా ప్రకోష్టం గతవతి। అగ్రిమవాక్యమస్తి యదా శిక్షకः వదన్ ఆసీత్ తదా ఛాత్రాः श्रुतवन्तः इति। भानु महोदय वाक्यं वक्तुं शक्नोति। महोदय पुंलिङ्गं शिक्षके वदति आसीत् तदा छात्राः श्रुतवन्तः। समीचीनं। संध्या महोदये। नमस्कारः महोदय। यदा दिलीपः स्नानं कुर्वन् आसीत् तदा जलागमनं स्थगितम्। दिलीपे स्नानं कुर्वति सति जलागमनं स्थगितम्। सुन्दरं समीचीनं। మహోదయ మహోదయ ఇక్కడ ఇది ఆసీత్ తదా అన్నది జవాబులో రావాలా మహోదయ అక్కడ లేదు అంటే అలాగే ఆసీత్ అనేటువంటిది అప్పుడు జరుగుతున్నప్పుడు భూతకాల అర్థాన్ని చెప్తోంది ఉంటే ఇంకా స్పష్టత వస్తుంది లేకపోయినా తప్పు లేదు ధన్యవాదాలు రమణ మహోదయ వదతు यदा पौत्रादयः क्रीडन्तः आसन् तदा मातामही सन्तुष्टा अभवत् पौत्रादिषु क्रीडत्सु मातामही सन्तुष्टा अभवत् सुन्दरम् अत्र पौत्रादिषु इति पौत्रादि इति शब्दः इकारान्त बहुवचन शब्दः पौत्रादयः पौत्रादीन् पौत्रादिभिः पौत्रादिभ्यः इति बहुवचने एव भवति मुन्नगु वारु इति बहुवचन शब्दः आदि शब्दः यदा रामादयः रामः इत्यादयः इत्यर्थे सर्वदा बहुवचने भवति तस्य सप्तमी विभक्तिः पौत्रादिषु क्रीडत्सु आसन् आसन् इति नावश्यकमस्ति सतीषु इति योजनीयं सत्यं अन्नपूर्णा भगिनी पृष्टवती समीचीनं अभवत् अहमपि अनवधानम् उक्तवान्
आसीत् इति आसीत् खलु तस्य सतीषु इति शब्दः योजनीयः तत्स्थाने सत्सु सतीषु सत्याम् इति पदं योजनीयं तर्हि पौत्रादिषु क्रीडत्सु सत्सु मातामही सन्तुष्टा पूर्वतनवाक्येपि किञ्चित् अवधानं कुर्मः शिक्षके वदति सति छात्राः श्रुतवन्तः दिलीपे स्नानं कुर्वति सति जलागमनं स्थगितम् इति वाक्यं सुन्दरम् अग्रे हेमकुमारी महोदय अग्रिमं वाक्यं वदतु आं महोदय यदा चन्द्रः उदयमानः भवति तदा कुमुदं विकसति चन्द्रे उदयमाने भवति कुमुदं विकसति सति चन्द्रे उदयमाने सति कुमुदं विकसति हेमकुमारी महोदय भवती पुनः वदतु अग्रिमं वाक्यं कुमारी महोदय उक्तवती इदानीं यदा अग्रजा पठन्ती भवति तदा अहं क्रीडामि అంటే అగ్రజాయాం పఠంతీయాం అహం సత్యాం అహం క్రీడామి उत्तमं कृष्ण महोदय महोदय पठन्त्याम् वస్తుందా पठन्त्याम् वస్తుందా पठन्त्यां नद्याम् इव पठन्त्याम् इति भवति पठन्त्याम् इति नास्ति చెప్పడంలో కొంచెం ఆలోచించడం వల్ల అలాగా ఈకారం లాగా వచ్చింది కృష్ణ మहोदय यदा यूयं चलनचित्रं पश्यन्तः भवथा तदा अहं निद्रां करोमि युष्मासु चलनचित्रं पश्यत्सु सत्सु अहं निद्रां करोमि सुन्दरं समीचीनं कस्तूरी महोदय यदा वृक्षः कम्पमानः भवति तदा पर्णानि पतन्ति क्षम्यतां वृक्षे कम्पमाने भवति तदा सति तदा पर्णानि पतन्ति पुनः तदा इति न आवश्यकम् महोदय वृक्षे कम्पमाने भवति सति पर्णानि पतन्ति सुन्दरं प्रसादराव महोदय आं महोदय यदा अहं गृहे अधीयानः भवामि तदा बालाः तूष्णीं भवन्ति अहं मयि गृहे अधीयाने बालाः तूष्णीं भवन्ति मयि गृहे अधीयाने बालाः तूष्णीं भवन्ति कति सति చెప్పలేదు మహోదయ సతి సత్యం అనేది అనివార్యం కాదు అక్కడ పెట్టచ్చు లేకపోవచ్చు మయి గృహే అధీయానే సతి బాలాः తూష్ణీం భవन्ति इत्यपि शुद्धं मयि गृहे अधीयाने बालाः तूष्णीं भवन्ति इत्यपि वाक्यं शुद्धमेव सति इति अनिवार्यं नास्ति सुन्दरम् अग्रे अस्ति श्रीमणि महोदय महोदय यदा लक्ष्मीनारायणः फलं भुञ्जानः भवति तदा तस्य मित्रम् आगच्छति लक्ष्मीनारायणे फलं भुञ्जाने सति तस्य मित्रम् आगच्छति उत्तमं कौण्डिन्य महोदय अग्रजः देवं वेदमानः अस्ति वन्दमानः अस्ति अनुजः अनुकरोति अग्रजे देवं वन्दमाने अनुजः अनुकरोति सुन्दरं समीचीनम् इदानीं सतिसप्तमी प्रयोगः क्रियापददृष्ट्या त्रिषु स्थानेषु भवति इति वयं ज्ञातवन्तः अथवा चतुर्षु स्थानेषु प्रथमम् अस्ति क्तप्रत्ययः यत्र अस्ति तस्य विशेषस्यापि सतिसप्तमी भवितुमर्हति यदा सा क्रिया अन्यां क्रियां ज्ञापयति समानः सन्दर्भः अस्ति एतत् कर्तरि अपि भवितुमर्हति कर्मणि अपि भवितुमर्हति द्वितीयस्थानं क्तवतु प्रत्ययः यत्र अस्ति तत्रापि ज्ञापक ज्ञाप्य भावः यत्र सम्बन्धः अस्ति
तत्र सति सप्तमी भवति। तृतीयं शत्रुप्रत्ययस्य प्रयोगेऽपि शत्रुप्रत्ययस्य विशेषस्य कर्तृपदस्य सति सप्तमी भवति यदा ज्ञाप्य ज्ञापक क्रिया संबंधः भवति। संबंधः सर्वत्र समानः। एवमेव यदि सः आत्मनेपदी धातुः तत्र चानच् प्रत्ययः भवति तत्रापि एषः एव नियमः। इदानीं नवमपाठे नवमः अभ्यासः अस्ति। अहं गतकक्षायामपि स्मारितवान्। भजगोविन्दं यद् स्तोत्रमस्ति तत्र सतिसप्तमी प्रयोगः बहुत्र अस्ति। भजगोविन्दं भजगोविन्दं गोविन्दं भज मूढमते, हे मूढमते गोविन्दं भज। अत्र सामान्यमस्ति। सम्प्राप्ते सन्निहिते काले, सन्निहितः कालः मृत्युकालः यदा सम्प्राप्तः भवति डुक्रीकरणे इति पठनं, डुक्री इति शास्त्राध्ययनं व्याकरणपठनम् इति भावः। अत्र व्याकरणपठनम् अन्यस्य कस्यापि अध्ययनं तेन भवतः रक्षणं न भवति इति डुक्रीकरणे इति कथनम् अस्मान् न रक्षति। डुक्री అనేది ఉచ్చరించేటువంటి శబ్దం, डुक्रीकरणे అనేది పదం। डुक्रीकरणे इति कथनम् अस्मान् न रक्षति इति ज्ञाप्यक्रिया। ज्ञापकक्रिया का संप्राप्तः। कः संप्राप्तः? आश्रयः कः? कालः। सः कीदृशः कालः? सन्निहितः, मृत्योः सन्निहितः, मृत्युकालः इत्यर्थः। तर्हि सन्निहिते काले संप्राप्ते डुक्रीकरणे इति पठनम् अथवा अध्ययनम् अस्मान् न रक्षति, भगवतः ध्यानं करोतु इति भावः। अत्रापि ज्ञाप्य ज्ञापकभावः सम्बन्धः अस्ति, किन्तु क्तवतु प्रत्ययः अत्र अस्ति। डुक्रीकरणे అనేటువంటి సప్తమి విభక్తి వాక్యంలో ఉన్న సప్తమి విభక్తి కాదు, డైరెక్ట్గా వాక్యం డూక్రీ అనేటువంటి ధాతు అర్థం ఏమిటి? కరణం అనే అర్థములో, యథా భూసత్తాయాం ఏధ వృద్ధౌ అనే ధాతువులకు ధాతువు అర్థము చెప్తాడు పాణిని మహర్షి. డుక్రీ అనేటువంటి ధాతువు ఏ అర్థంలో వస్తుంది? కరణే इति अर्थे इति सप्तमी विभक्ति नतु वाक्यस्य कोऽपि सम्बन्धः सप्तम्याः डुक्रीकरणे दांట్లో ఉన్నటువంటి సప్తమి విభక్తి శ్లోకంలో ఉన్న వాక్య సంబంధానికి సంబంధం లేదు. అగ్రే ఇక్కడ अत्र लेखनीयं सति सप्तमी युक्त पद शब्दान् लिखामः. सति सप्तमी कुत्र कुत्र अस्ति? प्रथम श्लोके सन्निहिते काले మూఢమతే వస్తుందా మహోదయ? మూఢమతే సంబోధన. ఏ మూఢమతే మూర్ఖ బుద్ధి అని మనల్ని ఉద్దేశించి చెప్తున్నారు శంకరాచార్య వారు. వయసి గతే కహ కామ వికారః शुष्के नीरे कः कासारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः. अत्र सति सप्तमी कति स्थानेषु अस्ति? वयसि शुष्के नीरे वयसि कति स्थानेषु इति प्रथमः प्रश्नः. कति स्थानेषु? चत्वारि स्थानानि सन्ति. चतुर्षु स्थानेषु सति सप्तमी प्रयोगः अस्ति. वयसि गते वयः गतः तदा कामविकारस्य किं प्रयोजनं? कामविकारस्य प्रयोजनं नास्ति అని చెప్పడం కోసం ప్రశ్న. కహ అనేటువంటి ప్రశ్న ఇక్కడ ప్రశ్న అడగడం కాదు, దాని యొక్క ప్రయోజనం లేదు ఇత్యర్థ. వయసి గతే కహ కామవికారः యదా వయః గచ్చతి తదా కామవికారस्य किं प्रयोजनं नास्ति. शुष्के नीरे कः कासारः कासारः చెరు మహోదయ వయః గతః వస్తదా మహోదయ? గతం వస్తుంది. వయః గతం వయః గతం వయః అనేది సకారాంత నపుంసకంగా శబ్దం. వయః వయసి వయాంసి మనః మనసి మనాంసి మయాంసి మనాంసి మనాంసి ఇవ వయాంసి ఇది ప్రయోగం. వయసి గతే కః కామ వికారः शुष्के नीरे कः कासारः यदा जलं भवति सः कासारः भवति.
यदा जलं शुष्कं तत् किं भवति क्रीडाङ्गणं भविष्यति बालाः गत्वा क्रीडन्ति क्रिकेट् फुट्बाल् इत्यादिकं क्रीडन्ति तर्हि तत् कासारः न भवति इति शुष्के नीरे यदा नीरं शुष्कं भवति तदा कासारः न भवति उद्यानं भवति क्षीणे वित्ते कः परिवारः यदा वित्तं क्षीणं भवति तदा परिवारः कः कोऽपि परिवारजनः न भवति सः नूतनम् इव पश्यति एषः कः अस्ति इति पश्यन्ति स्म కొత్తవారిని చూస్తారు ज्ञाते तत्त्वे कः संसारः तत्त्वं ज्ञातमस्ति तदानीं एषः संसारः कोऽपि नास्ति इति वयं चिन्तयामः एवं भज गोविन्दं गोविन्दं भज मूढम् अग्रे మహోదయ శుష్కి అంటే ఇది మామూలుగా ఎండిపోవడం మామూలుగా ఇప్పుడు చిక్కిపోవడానికి కూడా వాడతారా మహోదయ మనుషులు కుషః మహోదయ జ్ఞాతే తత్వే అంటే తత్వం తెలియడం జ్ఞాతం తత్వం జ్ఞాతమస్తి తత్వం జ్ఞాతం తెలిసిపోయింది అగ్రే यावद्वित्तोपार्जनसक्तः तावन् निज परिवारो रक्तः पश्चात् जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति गेहे अत्र सति सप्तमी कुत्र अस्ति जीवति जर्जरदेहे जर्जरदेहे जीवति सति कोऽपि वार्तां न पृच्छति सामान्य क्रियापदम् अडगरु इत्यर्थे न पृच्छति सामान्य वर्तमानकालिक क्रियापदం गेहे गृहे ఇంట్లో మనల్ని ఎవరు అడగరు బాగా డబ్బులు సంపాదిస్తూ తిరుగుతున్నప్పుడు ఏమనుకుంటారు ఎలా ఉన్నారు ఏం చేస్తున్నారు ఎలా ఉన్నారు అని పడుతున్నారు మంచం మీద పడుకుని ఉన్నారు వాడు ఏం సంపాదించేటువంటి పరిస్థితిలో లేడు అటువంటిప్పుడు వచ్చి ఎవరు పక్కన కూర్చోరు జర్జరము అంటే జీర్ణించినటువంటి శరీరంలో జీవిస్తూ ఉన్నటువంటి వ్యక్తిని ఎవరు అడగరు బతుకున్నావా లేదా ఎలా ఉన్నావా అని అడగడం తప్ప మీరేం చేస్తున్నారు మీరేం సాధించారు మీరేం చేయాలనుకుంటున్నారు ఇటువంటి ప్రశ్నలు ఏముండవు ఇంకా కుశల ప్రశ్నలు ఉంటాయి లేదు దయా ప్రశ్నలు ఉంటాయి తప్ప ఇది భావం గేహము అంటే ఇల్లు కదా సత్యం ఇంట్లో ఎవరు అడగరు దాని అర్థంలో ముసలివాడైపోయి మంచం మీద పడుకున్న తర్వాత ఇంట్లో వాళ్ళ మనుషులే మన వాళ్ళే మనల్ని అడగరు గృహములో ఉన్నటువంటి వాళ్ళే అడగరు చతుర్థ శ్లోక యావత్ పవనో నివసతి దేహే తావత్ పృచ్చతి కుశలం గేహే గతవతి వాయౌ దేహాపాయే భార్యా బిభ్యతి తస్మిన్ కాయే అతర్ సతి సప్తమి కతి స్థానేషు అస్తి గతవతి వాయో యావత్ పవనో నివసతి దేహే పవన పవన నాగచ్చతి నివసతి దేహే వాయో దేహాపాయే ఇత్యుక్తే ఏకమేవస్తి గతవతి వాయౌ ఏకమేవ అస్తి वायुः यदा गच्छति तदा कोऽपि अस्मान् न पृच्छति भार्या अपि बिभ्यति इति प्रश्नः कः अस्ति देहे इत्यत्र सप्तमी अस्ति किन्तु सति सप्तमी नास्ति यदा देहे शरीरे सप्तमी सामान्य सप्तमी पवनः वायुः प्राणवायुः निवसति तावत् अस्मान् सर्वेपि पृच्छन्ति कुशलं वा कथमस्ति आरोग्यं कथमस्ति किं कुर्वन्नस्ति कथं पठन्नस्ति इत्यादि అంటే యావత్ వచ్చింది కాబట్టి మనకి అక్కడ సప్తమి రాలేదు पूर्णं करोमि अनन्तरं पृच्छामि वायौ गतवती सप्तमी गतवती वायौ स्थानद्वयेपि सप्तमी भवेत् पवनः प्रथमा विभक्ति निवसति क्रियापदं देहे सप्तमी आश्रयः सामान्यः द्वितीयचरणे वायौ गतवती वायुः गतवान् इति वाक्यस्य सप्तमी वायौ गतवती देहपाये मरणं देहापायः इत्युक्ते मरणं मरणे सति भार्या अस्मान् दृष्ट्वा बिभ्यति तस्मिन् काये आ शरीरंलो भयपడుతుంది अत्र पदद्वयं सत्यं वायौ गतवती देहापाये सति इति पदद्वयं स्थानद्वयेपि सति सप्तमी अत्र
देहापायः इत्यत्र साक्षात् सप्तमी अस्ति देहस्य अपायः इत्यर्थः इदानीम् अत्र सति सप्तमी स्थानद्वयं गतवती वायौ देहापाये सति इति द्वयं प्रश्नः अस्ति वा इदानीम् अत्र देहापाये सति मरणము సంభవించినప్పుడు यदा देहापायः भवति मरणं भवति तदा इत्यर्थः अपि तत्र अस्ति अत्र सति इति अध्याहारं कुर्मः धन्यवादः महोदय बिभ्यति इत्युक्ते एकवचनः वा बहुवचनः वा महोदय बिभ्यति सामान्य अत्र बिभेति धातुद्वयमस्ति बिभ्यति बिभ्यतः बिभ्यन्ति इत्यपि अस्ति पश्यति पश्यतः पश्यन्ति वा बिभेति इति भिन्नमस्ति अत्र एकवचने अस्ति भार्या बिभ्यति एकवचने बिभ्यति बिभितः बिभन्ति बिभेति बिभितः बिभ्यति इत्यपि अस्ति सः धातुः भिन्नः एषः बिभ्यति इति धातुः भिन्नः अस्ति बिभ्यति परस्मैपदी आम् अस्तु महोदय बिभये इति एकः धातुः तस्य रूपाणि भवन्ति बिभेति बिभितः बिभ्यति इति रूपं द्वितीयमस्ति एतद् बिभ्यति इति अत्र एकवचने एव अस्ति महोदय वदतु महोदय अत्र श्लोके सत्सप्तम्यां कति स्तः कति सन्ति गतवती वायौ इत्यत्र गतवती वायौ इति सप्तमी महोदय देहापाये सति इत्यपि द्वितीयमस्ति द्वयमस्ति अत्र किन्तु देहापाये सति अन्यत् सप्तम्यां पदं किमस्ति नास्ति वस्तुतः देहापायः कस्य भवति मानवस्य भवति इत्यर्थः अत्र द्वितीयपदं नास्ति वस्तुतः तर्हि किम् अध्याहरणीयम् तदेव सति इति पदमस्ति खलु वस्तुतः सति इत्यपि अस्ति स्तः सन्ति इत्यस्यैव विशेषणं सम्बद्धं सति इति सति अध्याहरणीयं चेत् त्रीणि पदानि भवितुम् अर्हन्ति तृतीयपदं किम् पुनः वदन्नस्मि जागरूकतया शृण्वन्तु सति इति यत् पदमस्ति अस्ति इति क्रियापदस्य शत्रुरूपम् अत्रापि देहापायः यदा भवति तदा भार्या अस्मान् दृष्ट्वा बिभ्यति इति वाक्यम् इत्युक्ते देहापायः यदा भवति इति क्रियापदमस्ति खलु देहापाये सति इति तद्भारः भवति नाम देहापायः भवति इति सामान्यवाक्यं भवति इति वाक्यं सति इति पदद्वारा वयं स्वीकुर्मः यदा सूर्योदयः क्षम्यतां सूर्यः उदितः यदा भवति इति वाक्यमस्ति खलु तद्विनापि उदिते सूर्य इति वदामः तद्वत् अत्र भवति इति पदम् अध्याहरणीयं देहापायः यदा भवति इति अत्र अध्याहारः भवति इति क्रियापदम् महोदय अस्ति सन् इति खलु महोदय सन् सन्तौ सन्तः इदानीं सप्तमी विभक्ति सति सतोः सत्सु स्त्रीलिङ्गंలో सत्यां सत्योः सतीषु अने धन्यवादः भवति अस्ति ఈ రెండిటికి కూడా శత్రు రూపం సన్ సంతౌ సంతః సంతి సతి సత్యౌ సత్యః అనే రెండు శత్రు రూపాలు దేనికి భవతి భవతః భవంతి అనే దానికి అస్తి స్తః సంతి రెండిటికి కూడా సన్ అనేటువంటి శత్రు రూపం महोदय अत्र तस्मिन् काये इति अपि सप्तमी आगन्तुं भवितुम् अर्हति वा तस्मिन् शरीरे अत्र क्रिया का अस्ति क्रिया नास्ति आ शरीरंलो मरणम् इति क्रियाबोधः अस्ति गतवती वायु इत्यत्र क्रिया अस्ति तस्मिन् काये आ शरीरము నందు అంటే ఆ శరీరాన్ని చూసి భయపడుతుంది ఆ శరీరంలోనే భయం కలుగుతుంది అని అర్థం తప్ప
सति सप्तमी नास्ति अस्तु, सामान्य धन्यवादः। सप्तमी धन्यवादः మహోదయ ఈ యావద్విత్తోపార్జన సప్తహ దగ్గర జీవతి జర్జర దేహే అన్నారు కదా. జర్జర దేహే జీవతి అంటే జీవతి జీవన్ కి సప్తమి అంటారా? సత్యం సత్యం సత్యం. యదా జర్జర దేహే జీవతి అంటే జీర్ణించిపోయిన శరీరంలో జీవిస్తూ ఉండగా అనేది సతి సప్తమికి అర్థం. శత్రు ఇది చాలా చాలా కన్ఫ్యూజింగ్ కదా గురూజీ. ఏది ఏది పరస్మైపది క్రియాపదమో ఏది సప్తమియో అసలు చాలా కన్ఫ్యూజన్ ఇది వయం చింతయామः चेत् सर्वं कन्फ्यूज जगत् एव कन्फ्यूज अस्ति. महोदय एकवारं समापयामः. मन्दं यदा गच्छामः वयम् अस्माकं लक्ष्यं प्राप्नुमः. सर्वम् एकवारं क्रिया सप्तविभक्तयः त्रयः त्रीणि वचनानि दश लकाराः इति एवं चिन्तयामः चेत् कष्टं. मन्दं मन्दं वयं प्रयोगं कुर्वन्तः गच्छामः चेत् सर्वम् आगच्छति. कृष्णमहोदय इदानीं वदतु. गतवती वायौ देहापाये इत्युक्ते अत्र देहापाये विषयसप्तमी इति अहं स्वीकुर्मः. सतिसप्तमी गतवती वायौ एव सतिसप्तमी अस्ति. देहापाये देह अवसानसमये इति अर्थः भवितुमर्हति. अवसानसमयम् इत्युक्ते मरणात् पूर्वं खलु. देहापाये यदि देहापायम् इति अवसानसमये इति भवान् समयं स्वीकरोति मरणात् पूर्वतनभागः इत्येव खलु. देहापाये इत्युक्ते मरणसमये तदेव मरणानन्तरम् इति खलु. मरणानन्तरम् इत्युक्ते मृत्युः. मरणमिति क्रियां देहापायः देहस्य अपायः इत्युक्ते मरणमिति देहापायशब्दः क्रियां बोधयति. क्रियायां सप्तमीविभक्तिः कदा भवति? सति सप्तम्यामेव. देहापायः इति क्रियां बोधयति. मरणे मरणे इति सप्तमीविभक्तिः कदा भवति इत्युक्ते सति सप्तम्यामेव. మహోదయ అదే సూర్యుడు ఉదయిస్తున్నప్పుడు పువ్వులు వికసిస్తున్నప్పుడు అటు వెళ్ళాడు అలా 2 సార్లు వాడొచ్చా మహోదయ? ఉదితే సూర్యే ఉదితే ఇతి న భవతి. శత్రు చేయాలి. సూర్యుడు ఉదయిస్తూ ఉన్నప్పుడు పుష్పాలు వికసిస్తూ ఉండగా అక్కడికి వెళ్తున్నాడు ఇది ఖలు. శత్రు చేయొచ్చు. ఉదీయమానే సూర్యే పుష్పాణి వికసత్సు బహువచనం. రామः ఉద్యానం గతవాన్ ఇది వక్తుం శక్యతే. దోషः నాస్తి. ఇప్పుడు ఒక సతి సప్తమికి కన్ఫ్యూజన్ అంటున్నారు అందరూ. మీరు 2-3 సతి సప్తములు మీరు చేయొచ్చు. వాడచ్చా వాడకూడదా మహోదయ? అంటే ఇప్పుడు వయసు అయిపోయినప్పుడు దేహం పోయినప్పుడు భార్య భయపడుతోంది అన్నది తప్ప మహోదయ? దోషः నాస్తి. అత్ర అస్యవ ఖలు. తన్నాస్తి తన్నాస్తి అమ్మదాన్ని. गतवती वायौ इति भिन्नं. देहापायः भिन्नः. तद्वयमपि भिन्नतया सप्तमी अस्ति. ఇలా చెప్పొచ్చా మహోదయ? యదా వాయుః గచ్చన్ తదా భార్యः బిభ్యతి. यदा शरीरात् वायुः गतवान् तदा भार्या बिभ्यति. यदा देहापायः भवति तदा तस्मिन् शरीरे भार्या बिभ्यति. ఈ రెండు వేర్వేరు జ్ఞాపక క్రియలు. भवतु. तर्हि अत्र एतान् गीताश्लोकान् उच्चैः पठत. प्रथमाध्यायस्य 20, प्रथमाध्यायस्य 40 श्लोकः. एवम् अत्र 9 श्लोकाः दत्ताः सन्ति. अधः अपि दत्तमस्ति श्लोकः. तत्र सति सप्तमी इत्यस्य सामान्यवाक्यप्रयोगः अपि दत्तः अस्ति. एतद् किञ्चिदेकवारम् अवलोक्य परश्वः शनिवासरे कक्षायां वयं पृच्छामः. यदि सन्देहः अस्ति नो चेत् वयं नूतनपाठं तरप् तमप् इति पाठं पठिष्यामः शनिवासरे.
तर्हि अद्यत्र वयं कक्षां समापयामः शान्तिमन्त्रेण। पुनः अस्माकं शनिवासरे सायङ्काले समानसमये कक्षा भविष्यति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः। पुनः शनिवार। धन्यवादाः। धन्यवादः महोदय।